మాధ్యమంలో వీక్షిస్తున్న గృహస్థులు వారి వారి ఇష్టదైవాన్ని మనసులో స్మరించుకుంటూ ఇప్పుడు చెప్పేటటువంటి సంకల్పాన్ని తిరిగి చెప్పవలసిందిగా కోరుతున్నాం. శ్రియకాంతాయ కళ్యాణ నిధయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయ పరార్థే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహక్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమి నీలాసమేతస్య శ్రీ శ్రీనివాసస్వామినः కళ్యాణోత్సవం కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికలని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహంకారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. సర్వం శ్రీనివాసార్పణమస్తు. भगवान वेंकटेश्वर स्वामी बालाजी की जय हो। सप्तगिरीशाधीश भगवान वेंकटेश्वर स्वामी की जय हो। सप्त पर्वतों के पार हम सब को कल्याण करने के लिए भगवान वेंकटेश्वर स्वामी वैकुंठ से यहाँ पर अवतीर्ण हो चुके हैं। लगभग 5000 वर्षों पहले यह स्वयंभू शालिग्राम की मूल विराट मूर्ति तिरुमला के पावन पर्वत पर प्रकट हुई थी और तब से लगातार वे वैखानस आगमोक्त पद्धति के अनुसार पूजित हो रहे हैं। भगवान वेंकटेश्वर स्वामी बालाजी अत्यंत कृपालु हैं। वे सदा ही हम सब पर अपनी कृपा बरसाने के लिए तैयार रहते हैं, लेकिन उनकी एक ही शर्त है, एक ही अपेक्षा है उनकी, वह है हम सब सच्चे हृदय से उनका ध्यान करें, उनका स्मरण करें, केवल उनकी उपस्थिति का अनुभव करते रहें। भगवान के बारे में सोचना ही उनकी भक्ति होती है। और सत्य यह है। नीलासमेतस्य। శ్రీ శ్రీనివాస స్వామినః వైవాహికోత్సకర్మ అంగం సండిల పరిపరిసన సర్వతంత్ర పరిశుద్ధత్వం శాంతత్వం సహ పుణ్యావాచకర్మ కరిష్యన్ ఆదౌ నిర్విఘ్నేన సమాప్త్యర్థం విశ్వక్సేనారాధనం తదంగపూర్వే కరకారాధనం కరిష్యే. ఓం ధారా సుప్తశిమాన్ శేషోతరసరిస్వరూపో దేశో అపో బృహ్ణన్ పరిపాదిష్యే గుణాం దత్తాగం సుచిరగం శర్మ ఇదమాపస్వాశ్వతమా శాంతా శాంతమా శ్వాశ్వతమా పూతా పూతమా పుణ్యా పుణ్యతమా మేధ్యా మేధ్యతమాం తాం దృశా పుతా బ్రహ్మ పవిత్రేణ పుతా సూర్యసరస్వతి ఆపోవాయుధం సర్వం విశ్వాభూతాన్యావ ప్రాణావాప పరివాపో నమాపో సమ్రాడాపో విరాడాప స్వరాడాప ఛందా విశ్వాపో జ్యోతి విశ్వాపో యజ విశ్వాప సత్యమాప సర్వాదేవతాప పూర్భస్వరాపోం అస్మిన్ కుంభేంగా సేత్నవాయామి యదేశితం వృణే సహస్రం జ్ఞాపాటాపితా పుత్ర తేభ్యోనంద్రశతాదువిష్ణుష్యే దేవాముంచందమత సృష్ట్యా వరుణమావాహయామి ప్రేయస్మావాహయామి రిష్టాం బ్రదర్మావాహయామి యాదస్మృతివాహయామి వరుణాయ నమః వరుణస్యేదమాసనం వరుణాయ నమః ఇదం పాద్యం సమర్పయామి ఇదమర్ఘ్యం సమర్పయామి ఇదమాక్యం సమర్పయామి ఏతే ప్లదస్త్రోత్ర్యావరణ ఉపవేద పుష్పగంధదోబ్రీపాలంకారార్థాः ఇమే అక్షరా సర్వోపచారాः సర్వతీర్థేనం పుణ్యం పావనం సర్వకారణం విష్ణుమాధవోద్ధవం శ్రద్ధం సర్వమంగళదాయన కరిష్యమానసకర్మణాని విఘ్నేన సమాప్త్యర్థం విశ్వక్సేనారాధనం కరిష్యే. విశ్వక్సేనం దర్బాహుం శంఖచక్రసంయుతం జ్యాపతిం సంకేతం సుస్పర్ధవాహనం పూర్వాషాఢోద్భవం దేవం దక్షిణాకుమర్చేత్ ఆగ్నేయో స్వాదిదామేత్తాశీదాతమితోత్సంభవః వైరాజంతే సుతనుసత్తాం వృషాం దిశావధానామనాది యామే స్వాన్ దందాన్ దాతు. ఓం భూః పద్మాకారణే విశ్వక్సేనమావాహయామి శాంతమావాహయామి హరమావాహయామి అమితమావాహయామి తత్పత్నీం సూత్రవతీమావాహయామి వామేజ్యామావాహయామి తత్పత్నికి విశ్వక్సేనస్యేదమాసనం విశ్వక్సేనాయ నమః ఇదం పాద్యం సమర్పయామి ఇదమర్ఘ్యం సమర్పయామి ఇదమాచమనం సమర్పయామి సర్వోపచారార్థం అక్షతాన్ సమర్పయామి. విశ్వక్సేన స్మృత రాజా భగవాన్ సర్వకర్మణా తస్మాన్యను భాసిత కర్మణాన్ విఘ్నశాంతి ఆరంభే కర్మణాన్ విష్టే విజ్ఞానాన్ పరిసమాప్య చ కుర్యాత్ పరివారస్య విశ్వక్సేనస్య పూజనం భగవద్భిరజ్ఞాదః పుణ్యః పుణ్యాహం వాచయిష్యే. ఓం వాచదాం సుపుణ్యాహం కరోమి కురుష్వాస్త ప్రోక్షితం అస్తు. ప్రజాపతి ప్రేతాం ప్రేతాం భగవాన్ ప్రజాపతి శామ్యంతు ఘోరాని శామ్యంతు పాపాన్ శామ్యంతు వాయుదయः శుభాని వర్ధంతాం వర్ధంతాం శివాని శామ్యంతు ఘోరాని శామ్యంతు పాపాన్ శామ్యంతు వాయుదయः శుభాని వర్ధంతాం వర్ధంతాం శివాని శామ్యంతు ఘోరాని శామ్యంతు పాపాన్ శామ్యంతు వాయుదయः శుభాని వర్ధంతాం వర్ధంతాం శివాని. ఓం మతో దేవాः వంతునతో విష్ణుచక్రమే పృథివ్యా సప్తధామిః ఇదం విష్ణుర్విచక్రమే త్రయధానుదేవతం సమూఢమస్య వాగుం సరే త్రిణిపదావిచక్రమే విష్ణుర్గోపాదాభ్యः తతో ధర్మాణి ధారయన్ని విష్ణోः కర్మాణి పశ్యదేతో వృతాని భస్మసి ఇంద్రస్య యుద్ధసఖాः తద్విష్ణోः పరమం పదం సదా పశ్యంతి సూర్యः దివీవ చక్షురా తదం తద్విప్రాసో వన్యవోజార్ధభాగం దత్సవిందతే విష్ణోర్యత్పరమం పదం ద్రవిణోదా ద్రవిణశస్త్రస్య ద్రవిణోదా శరీరస్య ప్రేంసతే ద్రవిణోదా వీరవదేషణో ద్రవిణోధారాస్య దీర్ఘమాయుः యత్పుణ్యం నక్షత్రం తద్వత్కరు యదా భవిషం యదా why సూర్యవదేతి యత్ నక్షత్రం నేతి యావత్ తత్సూర్యాగచ్చేతి అత్ర హన్యం పశ్యేతి తావత్ గురుదత్కారీ స్యాత్ పుణ్యాः యవకృతే. ఓం భూః అతిపురాక్షష్టాయాం స్యాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం తన్నిల పరివేశన సర్వతంత్రవిషత్వం శాంతత్వం స పుణ్యావాచకర్మణి పుణ్యాహం బ్రంతః బ్రంతు పుణ్యాం కర్మణోస్తు కర్మణ పుణ్యాం బ్రంతః బ్రంతు పుణ్యాం కర్మణోస్తు కర్మణ పుణ్యాం బ్రంతః బ్రంతు పుణ్యాం కర్మణోస్తు. స్వస్తి నేంద్రార్ధస్వాస్త్ర పూషా స్వేదాः స్వస్తి నస్తార్క్షరిష్ణేమిः స్వస్తి నో బృహస్పతిర్దదాతు. ఓం భూః అతిపురోక్తిష్టాయాం స్యాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం సన్నిల పరిదవరిస్న సర్వతంత్రవిషత్వం శాంతత్వం స పుణ్యావాచకర్మణి స్వస్తి బ్రంతః బ్రంతు కర్మణే స్వస్తి కర్మణ స్వస్తి బ్రంతః బ్రంతు కర్మణే స్వస్తి కర్మణ స్వస్తి బ్రంతః బ్రంతు కర్మణే స్వస్తి. వృద్ధ్యాస్వాభ్యనం సాం సద్యాం త్రందేవం మిత్రధేయన్నోస్తు అనురాధాన్ హవిషా వర్ధయంతః శతం జీవేం సదస్వీరాः. ఓం భూః అతిపురోక్తిష్టాయాం స్యాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం సన్నిల పరిదవరిస్న సర్వతంత్రవిషత్వం శాంతత్వం స పుణ్యావాచకర్మణి వృద్ధిం భ్రంతః భ్రంతు కర్మరుద్ధతాం కర్మణ వృద్ధిం భ్రంతః భ్రంతు కర్మరుద్ధతాం కర్మణ వృద్ధిం భ్రంతః భ్రంతు కర్మరుద్ధతాం. వృద్ధిః సమృద్ధిः పుణ్యా సమృద్ధిः ఆపోహిష్టామయ భోస్థాన ఊర్జేదాదన మహేరణాయ చక్షే యోపస్ఫురమారదస్తస్సు వార్యతేన ఉషతీరివ మాత్రः తస్మారంగమాపో సక్ష్యాయ జన్మదా ఆపో జనేధాజనः హిరణ్యవర్ణాశ్చ పావకాయాः జాతः కస్సుభోజా సుందరः అగ్నియా గర్భం దద్రే విరూపాస్థానాపస్సగుస్థానాభవంతు. पवमानस्वार्जुनः पवित्रेण वितर्हिणिः यः पोता सपनात्मा पुनन्तमादेव जनाः पुनन्तमनवधिया पुनन्तु विश्वायवः जातवेदः पवित्रवते पवित्रेण मृणाहिमा शुक्रेण देवजिज्यते अग्ने कृत्वा मृणु येन देवाः पवित्रेण आत्मानं पुनते स्वाहा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं तदाद्यामुगं हिरण्यं तेन ब्रह्मविदा वयं पूतं ब्रह्म पुनीमहे इन्द्रस्य नीति सहमाप्नातु सोमस्यावृणः यमो राजा प्रम्नाभिः पुनात्मा जातवेदामूर्जं त्वाप्नातु तच्छयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवेः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। प्राच्याहान्ति देवार्तिरा मार्जयन्तां दक्षिणाजान् दिष्मासाः चतुरा मार्जयन्तां प्रतीच्याहान् दिशग्रहाः पशुवा मार्जयन्तां उदीच्यान् दिशाभोषदेव वनस्पतयः मार्जयन्ताम् ऊर्ध्वायाः मिति यज्ञः संवत्सरो यज्ञवतिर्मार्जयन्तां तोधराधरे नागेभ्यो मार्जयन्ताम् वास्तोः स्पदे प्रजानि यस्मान् स्वावीशानमिव भुवनः यत्ते महे प्रजन्नोषस्वत्सने षञ्चतुष्पदे वास्तोः स्पदे शग्मया संसदाते सक्षिमै शरण्या गातमत्याः आवक्षेमूते गेवरण्णो यूयं पादस्वस्य विश्रानः अमीवः वास्तोः स्पदे विश्वारूपाण्याभिषन् तथा सेवयेदनः अनोरणीयान् महतो महीयानात्मा गुहायानि दोष्यन्तो तमः वसति वेदशोको धातुः प्रसादान् महिमानमीशम् सप्तः प्राणाः प्रवन्ति सप्ताः सप्ताच्च समिदः सप्तजिह्वाः सप्त इमे लोकाये चरन्ति प्राणागुहास्यां नीताः सप्त सप्त वरुणान्मः सक्षणान्मः पुनः पाद्याचं समर्पयामि वरुणान्मः सक्षणान्मः तथा भासा गुडभारन्वेदयां ताम्बूलं समर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि वरुणान्मः सक्षणान्मः शोभनार्थं क्षेमाय पुनरागमनाय च। ओम नमो वेंकटेशाय। भगवान वेंकटेश्वर स्वामी बालाजी के इस परम पवित्र कल्याण महोत्सव में अब हम देखेंगे अंकुरार्पण का पवित्र कैंकर्य। अंकुरार्पण मिट्टी के पात्रों में जो आपके स्क्रीन पर दिखाई दे रहे हैं, इनमें नौ धान्यों के बीजों को डाला जा रहा है और तुलसी पत्र पुष्प आदि से आच्छादित करके जल सिंचित किया जा रहा है। इसे ही अंकुरार्पण सेवा कहते हैं। यह किसी भी उत्सव का शुभारंभ होता है, दैवीय उत्सव का। अंकुरार्पण के बिना दैवीय उत्सव संभव नहीं है, वह प्रेताविष्ट हो जाता है। अतएव अंकुरार्पण अति अनिवार्य कैंकर्य है, इसके बिना उत्सव संभव ही नहीं है, चाहे वो कोई भी उत्सव हो, चाहे ब्रह्मोत्सव हो। भगवान वेंकटेश्वर स्वामी बालाजी की इस अनुपम पवित्रतम कल्याणम में हम अभी ये देखिए, ये नौ धान्यों के बीजों को डाला जा रहा है अर्चक स्वामी द्वारा। अब इनमें जल सिंचित करके इस अंकुरार्पण का एक और महत्व महिमा यह है कि जिस प्रकार से ये अंकुरित होते हैं, इसमें से अंकुरण होता है, उसके अनुसार ही भविष्य की घटनाओं का आंकलन भी किया जाता है, भविष्यवाणी भी होती है। राजनीतिक, सामाजिक, प्राकृतिक इत्यादि घटनाएं जो विश्व में घटती हैं, उनका आंकलन भी यहीं से होता है। परमपिता परमेश्वर का कल्याण यानी कि उनका विवाह महोत्सव सभी जीवों के हृदयों में आनंदोल्लास का संचार कर रहा है, क्योंकि प्रकृति के परमाणु परमाणु में व्याप्त होकर के भगवान हर जगह अपनी दिव्यता को बिखेरे हुए हैं। वह हमारे हृदय के अंदर भी हैं, बाहर भी हैं, हर जगह है, लेकिन हम अपने मनोभावों के कारण ही उन्हें समझ नहीं पा रहे हैं। वे परमानंद है। भगवान का एक बार हमें स्पर्श मिल जाए या उनकी अनुभूति हमें हो जाए तो फिर पुनः लौटना नहीं पड़ेगा। प्रतिसर देवता ऋषि ओम षण्णोन्सत्तां स्वयं भ्रग्रीं तें तायां नागराजमावाहयामि, सहस्रेशमावाहयामि, शेषमावाहयामि, अनन्तमावाहयामि। प्रसरदेवताभ्यो नमः। इदमासनम्, इदं पाद्यं समर्पयामि, इदमर्घ्यं समर्पयामि, इदमाच्यं समर्पयामि, सर्वोपचारान् समर्पयामि। हरिः ॐ। स्वस्ति नः वेदामुष्णाभः, स्वस्ति देवे जनर्मणः, स्वस्ति पोषां सर्वदातनः, स्वस्ति द्यावाः पृथिवी सुचेतनाः, स्वस्तेः वायुं बभ्रामे सोमं, स्वस्ति पवनस्य स्मृतिः बृहस्पतिं सर्वगणं, स्वस्तेः स्वस्ति आदित्यासोः भवन्तनः, विश्वेः देवानोः अद्य स्वस्तेः वैश्वानरौ सरज्ञः, स्वस्तेः देवाः मन्त्रभो, स्वस्तेः स्वस्ति नः रुद्रः पात्वमसः, स्वस्ति मित्रावरुणा, स्वस्ति बुद्धिरेवती, स्वस्ति नेन्द्रश्चाग्निश्च, स्वस्ति नः इदेकृति, स्वस्ति बन्धामनुचरेम सूर्याचन्द्रमसामिव पुनर्थदाघ्नदा संगमेमहि, स्वस्तेनन्तार्क्षमृष्टनेमं महद्भूतं वायसं देवतानाम् असरघ्नमिन्द्रासकं समत्सु बृहद्यसोनावारुहेम अम्हों च माङ्गिरा सञ्जयं च स्वस्त्याः त्रयं मनसा साक्षं प्रेतपाणिशरणं प्रपद्ये सुस्थं बाधे स्वयन्नोऽस्तु शुभगं शुभम्। ओम नमो वेंकटेशाय। भगवान वेंकटेश्वर स्वामी बालाजी के इस परम पवित्र श्रीवारी कल्याणम में अब भगवान को वर रूप में पूजित करते हुए उन्हें रक्षाबंधनम उनके दाहिने हाथ में बांधा जाएगा। वैखानस आगमोक्त पद्धति के पवित्र श्लोकों के उच्चारण के मध्य भगवान का यह कल्याणोत्सव यहाँ हम सविनय पूर्ण आस्था भक्ति निष्ठा के साथ मना रहे हैं अर्चक स्वामियों के माध्यम से। अर्चक स्वामीगण वैखानस आगमोक्त पद्धति के प्रकांड विद्वान हैं और पीढ़ी दर पीढ़ी यहाँ पर वे सेवा करते चले जा रहे हैं। अभी जो अर्चक स्वामियों की पीढ़ी चल रही है यह 45वीं पीढ़ी है। लगातार तिरुमला में ये सेवारत हैं। इनकी पीढ़ियाँ प्रथम आचार्य अर्चक स्वामी थे श्री गोपीनाथ दीक्षित महाराज। उन्होंने ही प्रथम पूजा की थी भगवान वेंकटेश्वर स्वामी बालाजी के परम पवित्र मूल विराट मूर्ति की। भगवान के मंदिर का नाम है आनंद निलयम। तिरुमला में इस आनंद निलयम के गर्भगृह में भगवान वेंकटेश्वर स्वामी स्थिर मूर्ति के रूप में, एक शालिग्राम की मूर्ति के रूप में वहाँ पर खड़े रूप में सबको दर्शन दे रहे हैं। करोड़ों व्यक्ति भक्त आ रहे हैं और उनका दर्शन करके अपना जीवन धन्य कर रहे हैं। भगवान वेंकटेश्वर स्वामी की महिमा दिन प्रतिदिन बढ़ती जा रही है। भारत के ही नहीं विश्व के कोने कोने से भी लोग यहाँ आते हैं और दर्शन करके चले जाते हैं। भगवान वेंकटेश्वर स्वामी बालाजी का यह परम पवित्र मंदिर आनंद निलयम है। यहाँ पर भक्तों का जमावाड़ा रहता है और उनके भक्तिमय तरंगों में हम भी प्रेरित होते रहते हैं। पुराने प्राचीन समय में तीर्थ यात्रा की जाती थी उसका एक प्रमुख कारण हुआ करता था वहाँ पर भक्तों के दर्शन। भगवान तो हर जगह है। जो सच्चा भक्त है वह यह जानता है कि भगवान कण कण में है। इसका अर्थ है वे हमारे हृदय के अंदर भी है। उनको देखने के लिए जाने, उनका दर्शन करने किसी तीर्थ की आवश्यकता नहीं है। हाँ, लेकिन उस तीर्थ में जो भक्त आते हैं, सच्चे भक्त, उनका दर्शन हो जाए, उनके मुखों से, उनके शरीर से निकलने वाली भक्तिमय तरंगे हम सब का कल्याण कर सकती हैं। इसलिए प्राचीन समय में भी तीर्थ धाम इसीलिए किए जाते थे कि वहाँ पर हमें परम भक्तों के दर्शन हो जाएंगे, उनके चारों तरफ फैली हुई भक्तिमय तरंगों से हम स्पर्शित होकर के धन्य हो जाएंगे। अहम भक्त पराधीनो कहा है भगवान ने, मैं भक्तों के अधीन रहता हूँ। परमपिता प्रेम के भूखे हैं और कुछ नहीं, उन्हें प्रेम चाहिए, केवल हमारा विश्वास चाहिए उन्हें, हमारी कृतज्ञता से भरा हुआ समर्पण उन्हें चाहिए। फिर वो सब कुछ देने को तैयार हैं। उन्होंने दिया भी है भक्तों को, अपनी सारी शक्ति वो दे देते हैं भगवान भक्तों को, और स्वयं परतंत्र हो जाते हैं। भक्त जैसा कहता है वैसा करते हैं। इस प्रकार भगवान अत्यंत ही कृपालु हैं, दयालु हैं प्रभु। ये देखिए, ये रक्षाबंधनम दोनों माताओं को बांधा जा रहा है। भगवान के दाहिने हाथ में बांध दिया गया है, माताओं के बाएं हाथों में बांधा जा रहा है। यह प्रथम वधु माता श्रीदेवी महालक्ष्मी की अवतार हैं, भगवान के वक्षस्थल निवासिनी है, इनके बाएं हाथ में बांध दिया गया है। अब द्वितीय वधु माता भूदेवी, भूदेवी माता को भी ये रक्षाबंधनम बांधा जा रहा है अर्चक स्वामी के द्वारा। और ये देखिए, बाएं हाथ में माता के रक्षाबंधनम बांधा गया विवाह का। परमपिता की कृपा है, भगवान श्री वेंकटेश्वर स्वामी बालाजी की ही कृपा है कि हम इस परम पवित्र कल्याणोत्सव के दर्शन कर पा रहे हैं। अब अर्चक स्वामी को भी यह रक्षाबंधनम बांधा जा रहा है, जिससे कि ये निर्बाध हो करके इस परम पवित्र कल्याण महोत्सव का दर्शन करें और इसका संचालन कर सकें। प्रमुख अर्चक स्वामी अब अपने स्थान पर जाते हुए अब अग्नि प्रतिष्ठापन का परम पवित्र कैंकर्य होगा और अग्नि देव को साक्षी मानते हुए इस परम पवित्र कल्याणोत्सव को आगे बढ़ाया। ओम यतोन्विन्द्रं स्वाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाहार्धं शुद्धाशीर्वाहान् मुक्तु मयि देवाद्रेणमय जनता मयि आशीरस्तु मयि देवो देव्या होता रावणत पूर्वेरिष्टास्यां तन्वा सुवीराः मह्यै जन्तव्यान् हव्यागुत सत्यामन स्वयमेस्तु ये नामान्याहं कथमर्चनाहं विश्वे देवासाधिभोजतामे उद्धन्यमानमस्यामेध्यां वाप्मानं यजमानस्यन्तु शिवानस्सन्तु प्रजश्चन्ना माता पृथिवी तोकसादा उद्धन्यमानमस्यामेध्यां वाप्मानं यजमानस्सन्तु शिवानस्सन्तु प्रजश्चन्ना माता पृथिवी तोकसादा जातवेद भुवनश्रेति हिंसतपसोज निषदेः अग्निमश्वत्था दिव्यवाग्ं शमीगर्भार्जुनव्योम्यभूः उपावरोह जातवेदः पुनस्तं देवेभ्यो हव्यमहनः प्रजानन् आयुः गृणानो विदाति निहता सस्यवृषि। देवसविता पृथुव ब्रह्मज्ञानं ब्रह्मसाधिमस्रच वेनावः सबुद्ध्यापमासविष्टासश्चानुमतशिवः ब्रह्माणमावाहयामि प्रजातमावाहयामि पितामहमावाहयामि हिरण्यगर्भावाहयामि ब्रह्मस्येदमासनं सोमो धेनुं सोमर्वन्तमासं सोमो वीरं दातु साधन्यं थिगं सभें तस्मै सोमावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यत्तन्नागसृष्टेजमानोऽस्तु सप्तर्षीणां यज्ञं यजमांसदेहि ओं प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यत्तन्नागसृष्टेजमानोऽस्तु सप्तर्षीणागं सुधां मित्रलगस्तत्रिमं यज्ञं यजमांसदेहि ओं प्रोक्ष पवित्रे स्थो वैष्णव्ये स्थो यज्ञे स्थो वायुभूते स्थो विष्णुर्मनसा भूते स्थो यज्ञस्य पावने स्थः परशरस पवित्रे स्थो वैष्णव्यो देवसवितप्रसवनात्तच्छिद्रेण पवित्रेण वसो सूर्यसरस्वरापो देवीरग्रे भोग्रे भोग्र्यं यज्ञं यथाग्रे यज्ञपतिं दत्तष्पाणिन्द्रोत्तूर्ये प्रोक्षदास्था विष्णवे नमः। विष्णोस्तु भवसि पश्चिमसौ दिवेभ्यः विष्णोस्तु भवसि उत्तरदेवैः चैरञ्जं विष्णोस्तु भवसि श्रुतासि घृतासि ध्रुवासि तारुणासि वानस्पत्यो देवेभ्यः सन्दस्व ब्रह्मण्णभः प्रणेष्यामि यजमानवादं यच्छ प्रणयज्ञं देवतावर्ध्यत्तन्नागस्पृष्टेजमानोऽस्तु सप्तर्षीणागुं सुतां मित्रलोकस्तत्रिमं यज्ञं यजमांसदेः ॐ प्रणय सोमभः प्रणेष्यामि यजमानवादं यच्छ प्रणयज्ञं देवतावर्ध्यत्तन्नागस्पृष्टेजमानोऽस्तु सप्तर्षीणागुं सुतां मित्रलोकस्तत्रिमं यज्ञं यजमांसदेः ॐ प्रणय दक्षप्रणयतो ब्राह्मीण तीर्थेन प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोममावाहयामि प्रजातिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मर्तमावाहयामि रुद्राणावाहयामि अभावस्पृश्या ॐ श्रीविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनामावाहयामि पूषणमावाहयामि कक्षमावाहयामि सोमावाहयामि औपासने यज्ञमावाहयामि यज्ञेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठनृपाम् इन्द्राष्टनृपाम् यज्ञेष्टनृपां सोमाष्टनृपामि अग्नेष्टनृपां सोमाष्टनृपाम् अग्निसोमाभ्याष्टनृपामि प्रजापतिष्टनृपां ब्रह्मणेष्टनृपाम् इन्द्राष्टनृपामि वसुभ्योष्टनृपां मरुद्भ्योष्टनृपां रुद्रेभ्योष्टनृपामि अपोपस्पृश्या ॐ श्रीविष्णवेष्टनृपामि मित्राष्टनृपां वरुणाष्टनृपाम् आदित्येभ्योष्टनृपाम् अस्यभ्याष्टनृपामि पूष्णेष्टनृपां कक्षाष्टनृपामि सोमाष्टनृपामि औपासने यज्ञाष्टनृपामि यज्ञदिश्वेभ्यो देवेभ्योष्टनृपामि सर्वदेवेभ्योष्टनृपामि आज्यं त्रिपतिश्रियामि चरं त्रिपतिश्रियामि अग्ने ज्योतिषि समितसि स्वाहा अमृतं स्वारणमसि अन्ततं वृक्षो अन्तरतारातयः प्रतिष्ठरक्ष प्रतिष्ठारातयः चिक्पतिस्थापना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्रस्मै स्वाहा वाक्पतिस्थापना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्रस्मै स्वाहा देवस्ता सवितापना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्रस्मै स्वाहा मूलाग्राभ्यां संस्पर्शयित्वा अध्यच्य अक्षताम् आज्यान् चरुभिः ॐ इन्द्राय नमः अग्ने नमः ब्रह्माय नमः निरुद्ये नमः वरुणाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्नये नमः जातवेसे नमः सहोत्से नमः अविरप्रसे नमः पङ्क्तिरासे नमः विसर्पिणे नमः वैश्वानराय नमः अग्निपुरुषाय नमः एतेन मन्यस्वा नमतेन मन्यस्वा सरस्वेन मन्यस्वा षष्टिशतसहस्राः नितमक्षमर्भदमानया ऐन्त्यत्मा आत्मा जातवेदस्य नेत्रसवतेजयत्वद्देजास्मान् प्रजापतिब्रह्मोत्सेनान्नाद्येन समेधया अस्मिन् औपासनाढुण्डे ब्रह्मन् समुद्धम् आधास्य आधस्वा समेधे स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैत्यादिशानान्तं इन्द्राय स्वाहा अग्नेये स्वाहा सोमाय स्वाहा अग्निसोमाभ्यां स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्यः स्वाहा मरुद्भ्यः स्वाहा रुद्रेभ्यः स्वाहा अभावस्पृश्या ॐ श्रीविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्यः स्वाहा अश्विभ्याग स्वाहा पूष्णे स्वाहा अक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासने यज्ञाय स्वाहा यज्ञदेश्वेभ्यो देवेभ्यः स्वाहा सर्वदेवेभ्यः स्वाहा ॐ भू स्वाहा ॐ भुवः स्वाहा ओं स्व स्वाहा ॐ भूर्भुवः स्व स्वाहा एतेन मुग्रस्थाः हनुमतेन मुग्रस्थाः सरस्तेन मुग्रस्थाः देवसविताः प्रासामीः ॐ भूः अतिविरोचष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सर्माङ्गम् आकारहोमान्ते स्वरमन्तरपर्यातरुणात् प्रास्तार्थम्। अतो देवादि वैष्णवं करिष्ये। ऐतेन मुनिस्वा नूतेन मुनिस्वा सरस्तेन मुनिस्वा देवसवितः प्रसवा। ॐ मतो देवाः वन्तिनतो विष्णुचक्रमे पृथिव्या सप्तधां विश्वाहा इदं विष्णुर्चक्रमे त्रेधान देवदं समूढमस्य वागुंसरे स्वाहा त्रीणि पदां चक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि विश्वतो व्रतानि विश्वसि इन्द्रस्य यज्ञसखा स्वाहा तद्विष्णोः परमं पदं सदा पश्यन् सूर्यः दिवीव चक्षुरा तग् स्वाहा तद्विप्रासो विपन्यवोजार्धभागं दत्सविन्दते विष्णोर्यत्परमं पदग् स्वाहा। ॐ भू स्वाहा ॐ भू स्वाहा ॐ स्वाहा ॐ भूर्भुवः स्वाहा। ऐतेन मग्रस्थाः नमतेन मग्रस्थाः सरस्तेन मग्रस्थाः देवसवितः प्रासावीः। మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామె పెండ్లాడేరా. తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామె పెండ్లాడేరా. అలరి శ్రీ వెంకటేశ ఆడకు మము రప్పించి వలసినట్టు గరుడ ధ్వజమెత్తవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. చెంది ఊడిగపు వారు సేవ చేయకెవ్వరైనా అందముగా ఏగు పెండికి అంగమించేరా. చెంది ఊడిగపు వారు సేవ చేయకెవ్వరైనా అందముగా ఏగు పెండికి అంగమించేరా. అందపు శ్రీ వెంకటేశాడకు మమ్ము రప్పించి విందులతో నిట్టే తిరువీధులేగవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. వేదార్థ విదే విఖనసే నమః. శృతస్మృతినిధి పూర్ణం శాస్త్రకల్లోల సంకులం విష్ణుభక్తకం శుద్ధం వందే శ్రీమనోర్ణవం. అథ భగవతో మహాపురుషస్య శ్రీమదాది నారాయణస్య అచింత్యా పరివిశక్త్యా భ్రియమాణస్య మహాజలౌఘస్య మధ్యే పరిభ్రమణానాం అనేకకోటి బ్రహ్మాండానాం ఏకతమే పృథివ్యప్తేజో వాయువాకాశాహంకారమదవ్యక్తాఖ్య సప్తావృణీరావృతే అస్మిన్ మహతి బ్రహ్మాండే. ఆధారశక్తి శ్రీవరాహ కూర్మానందాష్టదిగ్గురోపరి ప్రతిష్ఠితానాం అతల వితల సుతల నితల ప్రతల మహాతల సాతల తలాతల సప్తపాతాళాక్ష సప్తలోకానాం ఊర్ధ్వభాగే భూలోక భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షణ్లోకానాం అధోభాగే మహానారాయమాణస్య ఫణిరాజస్య శేషస్య సహస్రఫణామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రతీకాఖ్యాష్టదిగ్దండ శుండాదండోత్తంపితే అమరావతి తేజావతి సంయమణి రక్షావతి సింధుమతి గంధవత్తిలకావతి యశోవతి ఇత్యష్టదేవ విరాజతే ఇంద్రాగ్ని యమనిరుతే వరుణవాయు కుబేరీశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాలోక జలవలయితే లవణేక్షుసరా సర్పితధి క్షీరశుద్ధోదకాఖ్య సప్తార్ణోపరిభూతే జంబూప్లక్షకుచక్రం చ సాగతాన్మణి పుష్కరాకాఖ్య సప్తద్వీపద్వీపతే మాహేంద్రమలయ సహ్యదృక్తమదృక్తమద్వింధ్య పార్యాత్రాఖ్య సప్తకులపర్వత విరాజితే భారత కిం పురుష హారీడాభృతభద్రాశ్వకేతుకమాలక రమణక కురువర్షాఖ్య న వర్షాణం మధ్యే భరతవర్షే మహాసరోరహాకార 50 కోటి విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబూద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయాः పూర్వదిగ్భాగే శ్రీ ఆదివరాహ క్షేత్రే మమ అనేక జన్మసు ఇహ జన్మని చ ఏతక్షణపర్యంతం బాల్యయౌవన కౌమార వార్ధకేషు రహసి ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దురితక్షయార్థం దశపూర్వేషాం దశాపరేషాం మత్వంశానాం మాతృవంశానాం సర్వేషాం పితॄణాం కుంభీపాకలోహితధామాది సంఘాతవ కాలసూత్రాది విదేభ్యో మహాఘోరేభ్యో నరకేభ్యः ఉత్తీర్య తిలై సూర్యమండలపర్యంతం కృతరాశీర్వర్షసహస్రావసానే ఏకైక తిలావృషక్రమేణ సర్వరాష్ట్రపకర సంహితకాలే శ్రీహరిలోకే నివాససిద్ధ్యర్థం త్రిగణీకృత అగ్నిష్టామతరాప్తాప్తోర్జామ శాంతవన వాజపేయ పౌండరీకాశ్వమేధాది శతకృత పుణ్యఫలావాత్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సాలోక్య సారూప్య సామీప్య సాయుజ్య చతుర్విధ మోక్షఫలసిద్ధ్యర్థం పరవ్యూహో అంతర్యామి అర్చావతార స్వరూపరుణైः భృగ్వాదిభిర్మన్వాదిభిర్దివ్యవశిష్టాద్యుక్తగ్రహ కన్యాదానకల్పోక్త కన్యాదాన మహాదానం కరిష్యే. అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్ర గదా పద్మాంకిత కోటి సూర్య ప్రకాశకస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమద్వైఖానస ఆగమోక్త ప్రకారేణ ఆంగిరస బార్హస్పత్య భారద్వాజ త్రియార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య మూలప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయకర్మణో ఖ్యాతివశాత్ ఉత్పత్తి స్థితిరే కారణభూతస్య శ్రీ మహావిష్ణోః పరవాసుదేవ శర్మణः పౌత్రాయ ఆంగీరస బార్హస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరానుద భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతాగణ నికుట మకుట మణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శరుణः పుత్రాయ ఆంగీరస బార్హస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరానుద భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ కౌస్తుభాలంకృతాయ దివ్య పీతాంబరధరాయ నిజావతారాయ స్వర్ణ గరుడవాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్య యౌవన స్వభావ లావణ్య తేజో రత్నాకరాయ అఖిల శాఖాధ్యాయినో శ్రవణ నక్షత్రే మకర రాసు జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామధర్వణ సకల వేదాధ్యాయినీం భార్గవ చవన అప్నవాన ఔర్వ వైదల పంచార్షే ప్రణాంత భార్గవసగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం అనంతగుణాత్మికాం భృగో సంకల్పతనయాం భార్గవీం ఉత్తర ఫల్గునీ నక్షత్రే కన్యారాసు జాతాయాం శ్రీ శ్రీదేవీ నామ్నీం. ఇమాం కన్యాం వృణీత్వమే దాస్యామి. ఋగ్యజుస్సామధర్వణ సకల వేదాధ్యాయినీం కాశ్యప ఆపత్సారణైధ్యవత్రయార్షి ప్రరాణిత కాశ్యపగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగణ సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం కశ్యప ప్రజాపతేః సంకల్పనీయాం కాశ్యపీం రేవతీ నక్షత్రే మీనరాశో జాతాయాం శ్రీ భూదేవీ నామ్నీం ఇమాం కన్యాం వృణీత్వమే దాస్యామి. కన్యాం కనకసంపన్నాం కనకాభరణేరుతాం దాస్యాం విష్ణవే తుభ్యం బ్రహ్మలోకం జిగీర్ష్యా. సాలంకృతాం మాం సాధ్వీం సుశీలాయ సుమేధసే ప్రేతోహం ప్రయచ్ఛామి సర్వకామ్యార్థసిద్ధయే. విశ్వంభరా సద్గుణ్య సర్వదేవతా ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతి. కన్యాదాన సముత్తోస్తి భవంతో మహాంతో నిగృహ్ణంతు. సుముహూర్తోస్తు. ओम नमो वेंकटेशाय। भगवान श्री वेंकटेश्वर स्वामी के इस पवित्र कल्याण महोत्सव में, यानी कि उनके विवाह महोत्सव में मंगल सूत्रों का प्रक्षालन किया जा रहा है पवित्र जलों द्वारा। भगवान वेंकटेश्वर स्वामी बालाजी का यह विवाह माता श्रीदेवी यानी कि महालक्ष्मी की अवतार तथा माता भूदेवी यानी कि हमारी धरती माता के साथ प्रतिदिन दोपहर 12 बजे इस तिरुमला के पवित्र पर्वत पर संपन्न किया जाता है। वैखानस आगमोक्त पद्धति के अनुसार यह विवाह महोत्सव संपन्न हो रहा है। अब यह भगवान का जो विवाह महोत्सव है, इसमें इन परम पवित्र मंगल सूत्रों का प्रक्षालन किया जा रहा है, जो दोनों जगन माताओं द्वारा धारण किए जाएंगे। परम पिता के आशीर्वाद से यह कल्याण महोत्सव लगभग 600 वर्षों से यहाँ पर संपन्न किया जा रहा है। लगभग 600 वर्ष पहले 15वीं शताब्दी में श्रीमान ताल्लपाका अन्नमाचार्य नाम के महान परम भक्त, निष्काम अनन्य भक्त ने इस परम पवित्र श्रीवारी कल्याणम का शुभारंभ करवाया था। आज भी 600 वर्षों बाद भी यह कल्याण महोत्सव पूर्ण आस्था, निष्ठा, विश्वास, भक्ति के साथ मनाया जा रहा है। अर्चक स्वामियों के माध्यम से भक्तगण इस परम पवित्र कल्याण महोत्सव का निर्वहन करवा रहे हैं। भगवान वेंकटेश्वर स्वामी की परम कृपा ही है कि हम सब इस परम पवित्र कैंकर्य का दर्शन कर पा रहे हैं। आइए हम सब इस परम पवित्र कल्याण महोत्सव का दर्शन पूर्ण आस्था विश्वास के साथ करें और अपना जीवन धन्य कर सकें। भगवान वेंकटेश्वर स्वामी सदा ही हम पर कृपालु रहते हैं और हमें इस 84 लाख योनियों के चक्र से निकालने के लिए वे हमें अनेकानेक अवसर प्रदान करते रहते हैं। लेकिन हम जब तक मंदिर में हैं भक्ति भाव रखते हैं और जैसे ही मंदिर से बाहर निकले अपने सांसारिक माया में उलझ जाते हैं। मंदिर में भी जो भक्ति भाव हमारा है वह अपने स्वार्थ की पूर्ति के लिए ही होता है। हम जब भी मंदिर जाते हैं भगवान से कुछ न कुछ मांगते हैं। भगवान भी सोचते होंगे कि ये मुझसे मांग रहा है, क्या मुझे नहीं मालूम है इसे क्या देना है। जिस प्रकार एक अबोध बच्चे को क्या चाहिए उसकी माँ को ज़्यादा अच्छा पता रहता है, इसलिए भगवान को सब कुछ पता है। आप केवल हाथ जोड़कर उनके प्रति तान् हस्ते कुरुत धासीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेतपश्यद सौभाग्यमत्वयि दत्तायाधास्तं विपरेतनां श्रिये जातश्रियः निर्याय श्रियम्बयो चन्द्रेभ्यो दाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्या समिधां तद्रौ माङ्गल्यान्तन्तनानेन लोकरक्षणहेतवे कंठे भद्रां शुभये रक्षस्तं भुवनत्रयं श्रीदेव्यै नमः। माङ्गल्यधारणमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु। सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु। प्रजापतिस्तोमगं राजा नमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेतवत्सत सौभाग्यमत्वयि दत्त्वायाधास्त्वं विपरेतना मेधिनी देवी वसुन्धरा स्यात् देवी वासवीः ब्रह्मवत्सहस्रतृणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः। माङ्गल्यधारणमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु। सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु। ఎటువంటి మోహము ఈ పెకునాతని మీద, ఎటువంటి మోహము ఈ పెకునాతని మీద ఘటించెనిద్దరికి కందువ వేడుకలు. ఎటువంటి మోహము ఈ పెకునాతని మీద ఘటించెనిద్దరికి కందువ వేడుకలు. ఎటువంటి మోహము ఆ ఆ. బ్రూతే అగ్నోలాజానోపంతి దీర్ఘాయురస్తరే భదరేదంతాం జ్ఞాతయో మస్వాహ ఉదాయసా స్వాయుషోదోహదేనాగుమృతేనోత్తర్జన్యస్య సుష్మేణ దస్థామదాగుం అణు విశ్వాబ్దత్వయాభ్యం ధారా ధన్యాయివ అతిగాహే మహిద్విషः. ఇమాం లాజానాపామి సమృద్ధికరణాన్ మమ తుభ్యంత సంవరణాం తదగ్నిరణమన్యతాం యన్నార్యో బ్రూతే అగ్నౌ లాజానోపంతి దీర్ఘాయురస్తరేపదరేదంతాం జ్ఞాతయో మస్వాహ ఉదాయుషా స్వాయుషోదోహదేనాగుమృతేనోత్తర్జన్యస్య సుష్మేణ దస్థామదాగుం అణు విశ్వాబ్దత్వయాభ్యం ధారా ధన్యాయివ అతిగాహే మహిద్విషः. ఇమాం లాజానాపామి సమృద్ధికిరణాన్ మమ తుభ్యంత సంవరణాం సదగ్నిరణమన్యతాం యన్నారివ బ్రూతే అగ్నౌ లాజానోపంతి దీర్ఘాయురస్తరేపదరేదంతాం జ్ఞాతయో మస్వాహ ఉదాయుషా స్వాయుషో దోహదేనాగుమృతేనోత్తర్జన్యస్య సుష్మేణోదస్థామృతాగుం అణు విశ్వావదత్వయా వయం ధారా ధన్యాయివ అతిగాహే మహిద్విషः. ఓం భో స్వాహ ఓం సో స్వాహ ఓం భో భో స్వాహ ఐతేన మగ్రస్థాః నమతేన మగ్రస్థాః సరస్తేన మగ్రస్థాః దేవసవితః ప్రాసాభిः ఓం భూః స్యాం శ్రీనివాసస్వామినः వైవాహికోత్సర్మాంగం లాజహోమాంతే స్వరమంతరప్రియాతృణాత్ ప్రయాస్తార్థం మత దేవాయ వైష్ణవం కరిష్యే ఐతేన మణిస్వా నమతేన మణిస్వా సరస్తేన మణిస్వా దేవదప్పసవా ఓం మతో దేవాः మంత్రిణతో విష్ణుచక్రమే పృథివ్యా సప్తధాం విస్వాహ ఇదం విష్ణుచక్రమే త్రేధాన దేవతం సమూఢమస్వాగం సురే స్వాహ త్రీణి పదాభిచక్రమే విష్ణుగోపాదాభ్యः తతో ధర్మాణి ధారయన్ స్వాహ విష్ణోः కర్మాణి పశ్యేతో వృతాని పశ్యసి ఇంద్రస్యేజ్జసఖా స్వాహ తద్విష్ణోः పరమం పదం సదా పశ్యన్ సూర్యः దివీపచక్షురా తదగ్గ స్వాహ తద్విప్రాసో పుణ్యమోజార్ధ్రవాగం తత్సవిందతే విష్ణోర్యత్రమం పదగ్గ స్వాహ ఓం భూ స్వాహ ఓం భో స్వాహ ఓం సో స్వాహ ఓం భూర్భో స్వ స్వాహ ఇతేన ముగ్రస్థాः అనుమతేన ముగ్రస్థాः సరస్తేన ముగ్రస్థాः దేవసతः ప్రాసావీः ఓం భూः అతిపురక్ష్టాయాం స్యాం శ్రీనివాసస్వామినः వైవాహికోత్సవర్మాంగం కర్మసాఫలితం పృష్టాతంత్రం కరిష్యే ఐతేన మణిస్వ నమతేన మణిస్వ సరస్తేన మణిస్వ దేవసతః ఓం యతస్య గర్భణోత్తరీర్థం విద్యానుని మహాకరం అగ్నిస్సృష్టాతం కరోతు స్వాహ అగ్నేः షష్టగతే స్వతः దాదేనాం కామానాగ సముద్రత్రే స్వాహ అగ్నేయే స్వాహ అగ్నేన్నాదాయ స్వాహ అగ్నేన్నమదే స్వాహ ప్రజాపతయే స్వాహ ఇంద్రాయ స్వాహ విశ్వేభ్యో దేవేభ్య స్వాహ సర్వాభ్యో దేవతాభ్య స్వాహ సర్వత్రైవాదిష్టం సర్వత్రైవాణాష్టం దేవతముస్మై స్వాహ అగ్నేः షష్టగతే స్వాహ వాస్తుపతే నమో వాస్తుపతే స్వాహ యన్మాత్మనామిందాబోదగ్నిస్తత్వనరः జాతవేదాభిచర్చని స్వాహ పునరగ్నిశ్చక్షురాత్మనేంద్ర బృహస్పతిः పునర్మేశ్వాజ్వం చక్షాత్మక్షో స్వాహ ఇష్టేభ్య స్వాహ వశిష్ఠేభ్య స్వాహ బేజం దృష్టే స్వాహ నిష్కృత్యై స్వాహ దేవరాధ్యై స్వాహ దేవీభ్య స్వాహ తనూభ్య స్వాహ వృద్ధై స్వాహ సమృద్ధై స్వాహ సర్వసమృద్ధై స్వాహ ఆస్త్రాయుతమత్యాస్త్రాయుతం షట్కురమత్యనోక్తం చేగ్నే అతిరిక్తం కర్మణో యచ్చేనమిఘ్న ప్రమాణ్ ప్రణీతి కల్పయన్ స్వాహ కృతాతిరేతి దేవాన్ స్వాహ యథోశేషధీమే స్వాహ సమిదస్ తేజోస్తేజమయ దేహి స్వాహ యమస్సధీ మే మృత్యోర్మే పాహి స్వాహ సూర్యస్సధీ మే చక్షుర్మే పాహి స్వాహ సోమస్సధీ మే చిత్తం మే పాహి స్వాహ వాయోర్ధి మే ప్రాణాన్ మే పాహి స్వాహ బ్రహ్మణోధి మే బుద్ధి మే పాహి స్వాహ సప్తతే అగ్నే సమిద సప్తైఫ సప్తశే సప్తామ ప్రియాణి సప్తహోత్రాः శుద్ధాత్వా ఇంది సప్తయోనిరావృణ స్వాగతేన స్వాహ అగ్నిర్భుక్తం వేదిర్భుక్తం దేవర్భుక్తం దేభుక్తం ఓషధి వనస్పతి గంధర్వాస్య భుక్తం అగ్నిర్జీర్ణం వేదజీర్ణం దేవజీర్ణం పృథివీజీర్ణం ఓషధి వనస్పతి గంధర్వాస్య జీర్ణం స్వాహ సమంతాంబరవిషాగుతేన సమాదిత్యేరుషు సంవరుద్భి సమింద్రేణ విశ్వేభిర్దేవేభిరంతాం దివ్యం నభో గచ్చతే స్వాహ సప్తతే అగ్నే సమిద సప్తైఫా సప్తయ సప్తామ ప్రియాణి సప్తహోత్రాः శుద్ధాత్వా ఇంది సప్తయోని ఆవృణ స్వాహ అగ్నిస్త్రిపదు వేదస్త్రిపదు దేవస్త్రిపదు హృదయస్త్రిపదు బ్రహ్మాద్యాస్త్రిప్యంతాం ఓషధవనస్పతి గంధర్వాస్తైర్త్రిప్యంతాం యదక్షప్రదామహ ప్రదామహ సాక్ష్యమస్తత్రిప్యంతాం ఐతేన ముగ్రస్థా అనుమతేన ముగ్రస్థా సరస్తేన ముగ్రస్థా దేవసవితः ప్రాసావీः పవిత్రమసి పవిత్రం మే భూయాత్ సహ పూర్ణమసి పూర్ణం మే భూయాత్ సహ సన్మే భూయాత్ స్వాహ. क्षमाम्नेः चेष्टाः प्राचाः दक्षिणतः परदेवनया पश्चिमतः परदेवनया उत्तरतः परदेवनया दक्षिणतः विष्णोः सदनमसि पश्चिमतः विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि। सर्वाण्यान् समूष्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष आप्यायन्त्वामिति जुहोति। आप्यायन्त्वामा भवोषधयो मरुतां पृषदेश्च दिवं गच्छततो नोष्टिमेरे स्वाहा। शुद्ध्यन्तां देवसदनं शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत्। अग्निमारुतयो भूतिः आदित्यः सोमो नमः। त्र्यायुषं जमदग्ने कृष्णस्य त्र्यायुषं हृद्देवानां त्र्यायुषं तन्मयस्तु त्र्यायुषं दीर्घायत्वाय बलाय शताय शतं च वचसे त्र्यायुषम्। आपोहिष्टामय भुवस्तान ऊर्जेदादना मेरणाय चक्षे योपस्वतभोरतस्तस्य बाधेतेन उषतीरिव मातरः तस्मारङ्गमापो सक्ष्या जन्मदा आपो जनयधाजनः यत्तेऽग्ने तेजस्वीनाहं तेजस्वी भूया समस्तेऽग्ने वर्चस्वीनाहं वर्चस्वी भूया समस्तेऽग्ने हरस्तेनाहं हरस्ते भूयासं। मयि मेधां मयि प्रजां मयि अग्निस्तेजो दातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्योद्भ्राजो दातु योक्षसूर्यं दृशे वृदगान्मातो नमः बिभ्राजमाण सर्वसमध्या समारुषभोरोहिदाक्षसूर्योपसन्मसावनातु ओञ्चमे सदस्यने यज्ञमदे नमस्या यतेः ज्ञानं तस्मै तस्मै धीमः बालकम्बा सत्यहीनं वा पुष्पहीनं वा होत्रहीनं वा वज्रसार्वाग्नि जातवेदसे भगवान् पञ्चर्थवो नमः। कायेन वाचा मनसेन्द्रियैर्वा कायेन वाचा मनसेन्द्रियैर्वा हृद्यात्मना वा प्रदेशस्वभावात् करोमि यद् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि। ब्रह्मणे नमः, सोमाय नमः। यथास्थानं यथासुखं प्रवेशयामि। अग्निपुरुषाय नमः। गुडोभारं निवेदयामि, आज्योभारं निवेदयामि। ओम नमो वेंकटेशाय। भगवान वेंकटेश्वर स्वामी बालाजी के इस परम पवित्र कल्याण महोत्सव के विवाह होम की पूर्णाहुति हो चुकी है। सभी आह्वान किए गए देवताओं को उनके उनके हव्य प्रदान करके ससम्मान विदा किया गया है। परम पिता के इस विवाह में हम सब भागीदार हैं। यह हमारे करोड़ों जन्मों के पुण्यों का फल ही है। भगवान के विवाह होम के पूर्णाहुति के उपरांत यह वारणमायरम का परम पवित्र कैंकर्य अन्नमाचार्य महाराज के वंशज और अर्चक स्वामी के द्वारा संपन्न किया गया। अब भगवान के गले में पहनी हुई पुष्पमाला को दोनों माताओं को बारी बारी से पहनाया जाएगा। ये देखिए, भगवान की पवित्र पुष्पमाला के दर्शन करें। प्रथम मधु मातेश्वरी श्री देवी मातेश्वरी महालक्ष्मी की अवतार भार्गव गोत्र में उत्तर फाल्गुन नक्षत्र के कन्या राशि में प्रकट हुई हैं। उसी प्रकार द्वितीय वधू माता भूदेवी कश्यप गोत्र के रेवती नक्षत्र के मीन लग्न में प्रकट है। भगवान वेंकटेश्वर स्वामी बालाजी भरद्वाज गोत्र के श्रवण नक्षत्र के मकर राशि में प्रकट हुए हैं भगवान। यद्यपि सारी राशियां, सारे नक्षत्र, सारे गोत्रों के अधिपति वे स्वयं ही हैं। कण कण में विद्यमान है परमपिता, लेकिन उनकी इस परिणय लीला में उन्होंने भरद्वाज गोत्र, श्रवण नक्षत्र एवं मकर राशि को चुना है। परमपिता का यह अद्भुत दिव्य परिणय इस वैकुंठ तिरुमला में संपन्न किया जा रहा है। यहाँ पर उपस्थित सारे दंपत्तिगण अत्यधिक ही भाग्यशाली हैं कि भगवान के कल्याण वेदिका के सम्मुख बैठने का उन्हें अवसर प्राप्त हुआ है। ऑनलाइन में टिकट ली जा सकती है यहाँ प्रवेश के लिए। 3 महीना पहले పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. वेङ्कटेशं ननाथो ननाथः। सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।